वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं याहरामि। अहं एसटीके रंगाचार्युलु आंध्रदेशे राजमहेन्द्रनगरे संस्कृतकलाशालायाः अध्यक्षपदीं निरूह्य इदानीं ततो निवृत्तोऽस्मि। अद्य सर्वतन्त्रस्वतन्त्रस्य वैयाकरणमूर्धन्यस्य भट्टोजिदीक्षितमहोदयस्य वैयाकरणमतोन्मज्जननामिका कारिका ग्रन्थस्य व्याख्यानभूते कौण्डभट्टविरचिते भूषणसारग्रन्थे सर्वेषां कारकाणाम् अन्वयार्थं क्रियासमभिव्याहारः आवश्यकः एवं कृतपूर्वीकटम् इत्यस्य विवरणं तत्र कर्तरिक्तप्रत्ययो वा उत कर्मणिक्तप्रत्ययो वा कथम् अविवक्षा इत्यादिकस्य विवरणं क्वचित् पदार्थेकदेशेपि क्रियायाः अन्वयः तुमुनुलो क्रियायां क्रियार्थायां सूत्रविहित तुमुन् प्रत्ययस्य क्रियायोगे एव साधुत्वं किन्नाम अकर्मकत्वम् अकर्मकत्वे भेदाः इत्येवं रीत्या मुख्यान् अंशान् अद्य प्रस्तौमि। प्रथमतः कारकाणाम् अन्वयार्थं क्रियायोगस्य आवश्यकता। पर्वतो वन्यमान् धूमात् महारसवतु इति वाक्यं लोकप्रसिद्धं एवं शास्त्रप्रसिद्धं च। तत्र पर्वति इति पक्षः साध्यं वह्निः हेतुः धूमवत्वं दृष्टान्तः महारसवतु। अत्र पर्वतो वह्निमान् धूमात् इति वाक्येन पर्वते वह्निरस्ति तत्र कारणं धूमवत्वम् इति तात्पर्यम् अवगम्यते। परन्तु पर्वतो वह्निमान् इत्यनन्तरं क्रियापदं नास्ति। अतः कारकाणां भावनान्वयः इति नियमम् अनुसृत्य क्रियापदसमभिव्याहारः आवश्यकः। मीमांसकानां मते वा अथवा धात्वर्थभावनायां सर्वेषां कारकाणाम् अन्वयः इति वैयाकरणानां मते वा क्रियापदम् आवश्यकमेव। तत्समभिव्याहारे एव कारकाणाम् अन्वयः सुलभः। अस्मिन् प्रतिज्ञावाक्ये महारसे इव महारसवतु इति वतिप्रत्ययान्तः। वतिप्रत्ययः सादृश्यार्थे विहितः। सादृश्यञ्च क्रियातः अवगम्यते। वत्यर्थसादृश्यस्य अनुयोगितासम्बन्धेन पक्षे अन्वयः। अत्र महारसपदं महारसवृत्ति वह्निकर्तृकसत्तापरः। पर्वतपदञ्च तद्वृत्ति वह्निपरम्। अतः अस्तीत्यध्याह्रियते। तथा च महारसवृत्ति वह्निकर्तृकसत्तासदृशी पर्वतवृत्ति वह्निकर्तृका सत्ता इति च अर्थबोधः जायते। अतः वत्यर्थसादृश्यस्य सत्तारूपक्रियायामेव अन्वयः। तदर्थमेव अस्ति इत्यस्य अध्याहारः आवश्यकः। तत्र वतिप्रत्ययः महारसे इव महारसवतु इति तत्र तस्यैव इति सूत्रेण विहितः।
पूर्वसूत्रात् नाम तेन तुल्यक्रिया चेद्वतिः इति सूत्रात् क्रियापदम् अनुवर्तते। अतः पर्वतो वन्यमान् भवितुमर्हति महारसवतु इति क्रियाध्याहारः कर्तव्यः। नैयायिकानां तु क्रियाध्याहारः अनावश्यकः इत्याशयः। तत्तु अयुक्तम्। यतोहि स्पृहेरीप्सितः इति सूत्रेण स्पृहति योगे ईप्सितस्य संप्रदानसंज्ञायां तद्वाचकात् चतुर्थी विहिता, यथा पुष्पेभ्यः स्पृहयति। यत्र केवलं पुष्पेभ्यः स्पृहयति इति विवक्षायां पुष्पेभ्यः इत्येतावन्मात्रप्रयोगे चतुर्थी सिद्ध्यर्थं स्पृहयति इति क्रियाध्याहारः कर्तव्य एव इति नैयायिकैरेव उक्तं। तद्रीत्या पर्वतो वन्यमान् धूमात् इत्यत्रापि क्रियायाः अध्याहारः आवश्यकः एव खलु। उभयत्रापि अनुशासनम् अनुसर्तव्यमेव। एकत्र अनुशासन अनुसरणौ, अन्यत्र अननुसरणौ इति चेत् शास्त्रमर्यादायाः उल्लङ्घनमेव स्यात्। यदि उक्तिप्रामाण्यं नाम आर्षवचनप्रामाण्यं न अस्माकम् आवश्यकं, किन्तु सर्वथा युक्तिप्रामाण्यमेव अस्माभिराद्रियते इति नैयायिकानाम् आशयः खलु। तदा उच्यते चेत् केवल पुष्पेभ्यः इत्यत्रापि स्पृहति योगाभावेपि चतुर्थी भवत्येव इति तैरङ्गीकर्तव्यं। तस्मात् सर्वत्र कारकान्वयार्थं क्रियायोगः आवश्यक एव। कृतपूर्वीकण्डं देवदत्तः। अस्मिन् वाक्ये कारकाणां क्रियायामेव अन्वयः। कृतपूर्वीकटं देवदत्त, भक्तपूर्वीयोदनं देवदत्तः इत्यादावपि अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया संबध्यते तद्वतु कृतपूर्व्यादिषु स्थिता इत्युक्तरीत्या अयञ्च श्लोकः भर्तृहरिविरचिते वाक्यपदीये वृत्तिसमुद्देश्ये वर्तते। भट्टोजीदीक्षितेन स्वकीयग्रन्थे नाम वैयाकरणमतोन्मज्जने उद्धृतोऽयं श्लोकः। तत्र अविग्रहा नाम न विद्यते ग्रहः ग्रहणौ यस्याः सा अविग्रहाः भेदरहिताः इत्यर्थः। गुणभूता इति यावत्। गतादिस्था अविग्रहा गतादिस्था। गतादिस्था नाम गतपाकादिपदोपस्थाप्य धात्वर्थरूपा क्रिया। अविग्रहा कर्तुः पृथक्त्वेन ग्रहणरहिता सती यथा ग्रामादिकर्मभिः संबध्यते तद्वतु कृतपूर्व्यादिषु कृतपूर्वी भुक्तपूर्वी अधीति इत्यादिषु स्थिता या क्रिया संबध्यते कटादिकर्मभिः संबध्यते इति कारिकार्थः। इनिप्रत्ययस्य कर्तरि विधानात् तस्य क्रियापेक्षायां प्रत्यासत्य करोत्यर्थक्रिया संबध्यते इति भावः। पूर्वादिनिः इति सूत्रं वर्तते। अत्र श्राद्धमनेन भुक्तौ इनि ठनौ इति सूत्रात् अनेन इति कर्तृतृतीयान्तम् अनुवर्तते। पूर्वं कृतौ अनेन इत्यर्थे अनेन सूत्रेण इनि प्रत्यये पूर्वी इति भवति। अनन्तरं सपूर्वाच्च इति सूत्रं वर्तते। अनेन इति कर्तृतृतीयान्तं पूर्वादनि इति सूत्रं च अत्र अनुवर्तते। यथा कृतपूर्वी कटं देवदत्तः। कटः पूर्वं कृतः अनेन इति लौकिकविग्रहे कृतशब्दस्य पूर्वशब्देन सहसुपा इति सूत्रेण प्रथमो समासः। अत्र कृता अं पूर्व अं इति अलौकिकविग्रहे
कटस्य असन्निहिततया कर्मत्वेन अन्वयासंभवात् क्रुञ्धातोः तदानीम् अकर्मकतया कर्मणित्यप्रत्ययस्य असंभवे नपुंसके भावे क्तः इति क्तप्रत्यये सति कटशब्दसापेक्षत्वस्य तत्र अभावात् सविशेषणानां वृत्तिर्न इति निषेधस्य प्रवृत्तिरेव नास्ति। अतः सामर्थ्यस्य सत्वात् साहसोपेतिसमासः सिद्ध्यत्येव। एवं सपूर्वाच्चा इति सूत्रविहित तद्धित इनि प्रत्ययस्य सिद्ध्यति। तथा च कृतपूर्वी इनि प्रत्ययान्तस्य तद्धितान्तस्य पूर्वं कृतवान् इत्यर्थः पर्यवस्यति। ततः किं कृतवान् इति कर्मजिज्ञासायां कटमित्यन्वेति गुणभूतयापि क्रियया कारकसम्बन्धस्य कटं कृतवान् इत्यादौ सम्भवति। तथा च एककटाभिन्नाश्रियक तदनुकूलव्यापारवदभिन्नः देवदत्तः इति स्याद्बोधः। अत्र च क्रुञ्धातुः तप्रत्ययः पूर्वशब्दः इनि प्रत्ययः इति भागचतुष्टयमस्ति। तन्मात्रशक्तिज्ञानसहकृतैव अत्र तद्धितान्तशक्तिः सहकारी। तथा च क्रुञ्धातुः तप्रत्यय पूर्वशब्द इनि प्रत्यय शक्तिज्ञानसहकृत तद्धितान्तशक्त्यैव पूर्वकालक्रियाकर्तॄणां परस्परविशिष्टानां बोधः न तु कृदन्तशक्तिज्ञानमपि सहकारी। एवञ्च पाक इच्छादौ धात्वर्थमादाय कर्मकरणादिविभक्तिवतु कृतपूर्वीकटम् इत्यादावपि कर्त्राद्यर्थका प्रत्ययाः भवन्ति। एवं भुक्तपूर्वीबोधनं देवदत्ता इत्यादावपि एवमेव कारकाणां क्रियायामेव अन्वयः। एवं पदार्थेकदेशेऽपि क्रियान्वयः। कृत्यद्धित समास एकशेष सनाद्यन्ताः पंचवृत्तयः। समर्थपदविधिः इति सूत्रबोधिते एकार्थी भावः पंचवृत्तिषु उपदिष्टः सूत्रकारैः। अतएव समासादिषु समुदायशक्तिः आश्रियते वैयाकरणैः। समुदायशक्तेरेकत्वात् राजपुरुषे इत्यत्र यथा समासवृत्तिः प्रवर्तते न तथा रुद्धस्य राजपुरुषः इत्यादौ प्रवर्तते। पदजन्यप्रतीतिविशेष्यः पदजन्यप्रतीतिविशेष्येणैव अन्वेति न तु पदजन्यप्रतीतिविशिष्ट एकदेशेन इति। अयमेव पदार्थप्रदार्थेन अन्वेति न तु पदार्थेकदेशेन इति न्यायस्य आशयः। अत एव च आदिभूतः यः पाकः तत्कर्ता इत्यर्थे आदिपाचकः इति प्रयोगः न साधुः। गतः ग्रामो देवदत्ता इत्यादौ गमनकर्तृरूपगत पदार्थेकदेशभावनायां न कर्मणः अन्वयः। कृतपूर्वीकटमित्यत्रापि कटस्य इत्यर्थककर्तुश्च पर्यायैकदेशकुर्यर्थे अन्वयः कथमिति शंका च जायते। एवञ्च गतो ग्रामं देवदत्त इत्यादौ गमनकर्तृरूपगत पदार्थेकदेशभावनायां न कर्मान्वयः। कृतपूर्वीकटम् इत्यत्रापि कटस्य इन्यर्थकर्तुश्च पर्यायैकदेशकुर्यर्थे अन्वयः कथम् इति शंका च अत्र जायते। परन्तु नित्यसापेक्षेषु एकदेशेऽपि देवदत्तस्य गुरुकुलं चैत्रस्य नत्ता इत्यादौ पदार्थेकदेशभावनायामपि क्रियायाः अन्वयः। यथा देवदत्तस्य गुरुकुलम् इत्यत्र यत्र यत्र गुरुत्वज्ञानं तत्र तत्र गुरुत्वस्य निरूपकं किम् इत्याकाङ्क्षायाः सत्त्वेन आकाङ्क्षायाः व्यापकत्वं
గురుత్వజ్ఞానస్య చ వ్యాప్యత్వమితి వ్యాప్యజ్ఞానవిషయత్వం గురుత్వే ఇది గురుత్వం నిత్యశాకాంక్షం ఏవమాదిషు నిత్యశాకాంక్షేషు సతిగమకే ఏకదేశోపి అన్వయః యుక్త ఏవ గమకత్వమేవ ఏకదేశాన్నయే వృత్తి ప్రయోజకం నతు నిత్యసాపేక్షత్వం ఇది దేవదత్తస్య యో గురుః తస్య గురుకులం ఇత్యన్వయః తస్మాత్ యత్ర అస్తి గమకత్వం తత్ర ఏకార్థీభావేపి భవతి విశేషణయోగः అత్ర చ శివభాగవతः అయశూరः ఇది సూత్రస్థ మహాభాష్యకార ప్రయోగ ఏవ గమకం భవతి అతయేవ భర్తృహరిణా ఉక్తం సముదాయేన సంబంధः येषां गुरुकुलादिना संस्पृश्य अवयवांस्तेतु युज्यन्ते तद्वता सः इत्युक्तम् एवञ्च कारकाणां भावनायामेव अन्वयः तत्र भावनायामेव साक्षात् परम्परया वा कारकाणाम् अन्वयः इति विना क्रियासम्बन्धो अन्वयः न सुकरः पुनः वच्मि इमां पंक्तिम् एवञ्च कारकाणां भावनायामेव अन्वयः इत्यनेन भावनायामेव साक्षात् परम्परया वा कारकाणाम् अन्वयः इति भावनाघटितसम्बन्धं विना अन्यत्र अन्वयः अशास्त्रीय एव तुमन्नन्तेपि क्रियायोगे एव साधुत्वम् तुमुन्वलौ क्रियायां क्रियार्थायामिति सूत्रेण तुमुन् प्रत्ययः विहितः भविष्यतिगम्यादयः इति सूत्रात् तु भविष्यति इति पदम् अनुवर्तते क्रियार्थायां क्रियायाम् उपपदे भविष्यदर्थे धातोः तुमुन्वलौ इत्येतौ प्रत्ययौ स्तः यथा कृष्णं द्रष्टुं याति कृष्णं दर्शको याति इत्यादि अत्र तुमुनः मान्तकृत्वात् कुरुन्मेजन्त इति सूत्रेण अव्ययत्वात् अव्ययकृतो भावे इति वचनात् भावे तुमुन् भवति एवं ओदनं भोक्तुं पचति अत्रापि तुमुन् प्रत्ययः धात्वर्थ अनुवादक एव भावे विधानात् उद्देश्यत्व भावरूपं तादर्थ्यमपि तुमुन्योग्यं तच्च संसर्गः प्रकृत्युपपदार्थयोः तादर्थ्यवतु समानकर्तृकत्वमपि इह अभिधानबललभ्यः संसर्गः ओदनं भोक्तुं पचति इत्यादितः ओदनकर्मक भविष्यद्भोजनोद्देश्यकं भोजनकर्तृकं पचनम् इति बोधः एवञ्च तुमुनः क्रियायोगे विधानात् क्रियापदस्य साध्यत्वविशिष्टे एव वृत्तेः पाकः इत्यत्रापि साध्यत्वविशिष्टक्रियाभारात् तद्योगेपि भोक्तुं पाकः इत्यत्रापि प्रकृत्या साध्यत्वविशिष्टक्रियाभाराच्च तद्योगेपि भोक्तुं पाकः इति तुमुन् सिद्ध्यति अत्र धातुप्रतिपाद्यक्रियायाः गुणभूतेपि तन्निमित्तकस्य तुमुनः साधुत्वं सिद्ध्यति एवमेव भुक्त्वा पाकः इत्यत्रापि समानकर्तृकयोः पूर्वकाले
समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः त्वा भवति। अस्मिन् गयन्तप्रयोगेपि धातु प्रतिपाद्यक्रियायाः गुणभूतत्वेपि साधुत्वं सिद्ध्यति। इदानीं कुटपूर्वीकटम् इत्यत्र न कर्मणि क्तप्रत्ययः किन्तु भावे क्तप्रत्ययः इत्युक्तं तत्प्रसंगवशेन कटरूपकर्मणः अविवक्षया धातोरकर्मकत्वेन नपुंसके भावे क्तप्रत्यये कटरूपकर्मणः सापेक्षत्वाभावेन सामर्थ्यमस्ति इति कृत्वा तत्र सासुपेदसमासः सिद्ध्यति। अत्र कर्मणः अविवक्षया धातोः अकर्मकत्वं शास्त्रे एव प्रतिपादितम्। एवं भर्तृहरिणा वाक्यपदीये अकर्मकत्वे भेदाः स्पष्टीकृताः। यथा चेत् धातोरर्धान्तरे वृत्तेः धात्वर्थेन उपसंग्रहात् प्रसिद्धेः अविवक्षातः कर्मणो अकर्मिका क्रिया इति। चतुर्भिः प्रकारैः एवं धातुः अकर्मिका भवति। यथा चैत्रः भारं वहति, अस्मिन् वाक्ये धातुः सकर्मकः। फलव्यापारयोः भिन्नाधिकरणवृत्तित्वात् धातूनाम् अनेकार्धत्वात् वह धातुः प्रापणार्धातिरिक्तार्थान्तरे प्रयुक्तः। तदा सकर्मक वह धातुः अकर्मको भवति। यथा नदी वहति, अत्र वह धातुः प्रस्रवणार्थकः। सो अर्थः लोके प्रसिद्ध एव। धातूनाम् अनेकार्धत्वम् इत्यस्य लोके शास्त्रे वा प्रसिद्धेषु अर्थेष्वेव धातुः प्रयोक्तव्यः इति तदर्थः। वह धातोः प्रस्रवणार्थकत्वप्रसिद्धमपि नदी वहति इति धातुः अकर्मको भवति। एवं देशान्तरप्रापणार्थकः सकर्मकः वह धातुः जलस्रवणरूप अर्थकत्वेन किमिति कर्माकाङ्क्षायाः अभावात् अकर्मको भवति वह धातुः। एवमेव धातोरर्धान्तरे वृत्तेः इत्यादिषु अयञ्च विशेषः। यथा भारं वहति नदी वहति, यथा वा वर्षति, अत्र कर्तरिक्तप्रत्ययः। वृष्टो देवः अयोपि धातोरर्धान्तरे वृत्ते इत्यस्य उदाहरणं हरति। यथा रुधिरं वर्षति, शरान् वर्षति, पांसवो वृष्टाः इत्यत्र कर्मणि क्तप्रत्यये एव। धात्वर्थक्रियायां यदि कर्म अन्तर्भवति सदा स धातुरकर्मकः। नाम स्वतन्त्रकर्ता इति सूत्रेण धात्वर्थव्यापाराश्रयः कर्ता इत्यवगम्यते खलु। एवं कर्तृभिस्तम्भं कर्मेति धात्वर्थव्यापारजन्यफलाश्रयं कर्म भवति। यत्र धात्वर्थव्यापाराश्रयत्वं धात्वर्थफलाश्रयत्वञ्च नाम फलव्यापारयोः एकमेव, नाम धात्वर्थफलव्यापारयोः एक एव अधिकरणं भवति। तत्र क्रियान्तर आकाङ्क्षायाः अभावात् सोऽयं धातुः अकर्मको भवति। यथा चैत्रः जीवति, अस्मिन् प्रयोगे जीवधातोः प्राणधारणानुकूलो व्यापारः अर्थः। अत्र प्राणधारणानुकूलो व्यापारे नाम धात्वर्थक्रियायां प्राणधारणे कर्म अन्तर्भवति। यथा चैत्रः हसति,
हसे हसने ఇది బాదిగణితపడితోయం ధాతు అస్య ధాతోః హసనమేవ ఫలం తదనుకూల వ్యాపారः నామ తాల్వోష్టపుటదంతాది వికాసాత్మకः వ్యాపారస్య అర్థः అత్రాపి ధాతుర్ధక్రియాయాం కర్మాంతర్భావేన అకర్మకో ధాతురితి వ్యవహారः ఏవం ఘటో అస్తి అస్తి ఇత్యస్య ఆత్మానం బిభర్తి ఇత్యర్థः అత్రాపి సత్తారో ఉపరస్య తదనుకూల వ్యాపారే అంతర్భావాత్తు పునః ఫలాశ్రీ విషయే అనుయోగాభావాత్తు అయం సత్తార్థకः ధాతుః అకర్మక ఏవ యత్ర అవ్యభిచారేణ ప్రతినియతస్య కర్మణః ప్రతీతిః తత్రాపి అకర్మికా క్రియా ఇత్యేవం వ్యవహారः యథా వర్షతి అయంచ వృషుసేచన ఇది ధాతుః తత్ర హి యథా వర్షణక్రియాయాం అవ్యభిచారాత్ దేవः కర్తా ప్రతీయతే తథా కర్మాపి జలలక్షణమితి ప్రసిద్ధిః అతః అకర్మకత్వాస్య కర్తరి వృష్టో దేవः ఇది క్తప్రత్యయः నతు కర్మనిక్తప్రత్యయः అవివక్షాతः అకర్మకత్వం విద్యమానోపి వా యత్ర కర్మసంబంధः క్రియామాత్ర ప్రతిపాదన తాత్పర్యాద్ వివక్ష్యతే తత్రాపి అకర్మకత్వం సంభవత్యేవ యథా దీక్షితः న దదాతి న జుహోతి అత్ర దాన హవన రూప కర్మణః నిషేధాత్ నామ క్రియా సంబంధ అవివక్షయ భావే ఏవ ప్రత్యయః ఏవమేవ కృతపూర్వీ కటం ఇత్యత్రాపి కటమితి సమాస ప్రవృత్తివేలాయాం అసంబంధాత్తు భావే క్తప్రత్యయః అనంతరమేవ కర్మణా సంబంధः ఏవం గుణభూతాం క్రియాం ఆదాయ కృతోర్థప్రత్యయానామపి ప్రవృత్తిః భోక్తుం పాకః अस्मिन् प्रयोगे क्रियार्थायां क्रियायाम् उपपदे तुमुन्नलौ क्रियायां क्रियार्थायाम् इति सूत्रविहित तुमुन् प्रत्ययः गुणभूतां क्रियामादाय भवति तदैव भुक्तापाकः इति प्रयोगेपि समानकर्तृकयोः धात्वर्थयोः पूर्वकाले विद्यमानात् धातोः समानकर्तृकयोः पूर्वकाले इति सूत्रेण गुणभूतां क्रियामादायैव त्वाप्रत्ययः भवति तद्वदेव गुणभूतां क्रियामादाय कृतोऽर्थप्रत्ययाः भवन्त्येव कृतोऽर्थप्रत्ययास्तु संख्यायाः क्रियाभ्यावृत्तिगणने कृतसुचु इति सूत्रेण कृतसुच् प्रत्ययः यथा पंचकृत्तो भुङ्क्ते एवं द्विस्त्रिशतेभ्यः शुचु इति सूत्रेण सुत्प्रत्ययः विहितः द्विर्भुङ्क्ते तथा एकस्य सकृच्च कृत्वोर्धास्तु संख्यायाः क्रियाभ्यावृत्तिगणने कृतसुचु इति सूत्रेण कृतसुच् प्रत्ययः भवता पाणिनिना विहितः यथा पंचकृत्तो भुङ्क्ते एवं दुश्चतुर्भ्यः शुचु इति सूत्रेण सुच्प्रत्ययः विहितः द्विर्भुङ्क्ते इत्यादि कृत्वोर्थास्तु संख्यायाः क्रियाभ्यावृत्तिगणने कृतसुचु इति सूत्रेण सुच्प्रत्ययः भवता पाणिनिना विहितः यथा पंचकृत्तो भुङ्क्ते एवं द्विस्त्रिशतुर्भ्यः शुचु इति सूत्रेण सुच्प्रत्ययः द्विर्भुङ्क्ते इत्यादौ तथैव एकस्य सकृच्च इति सूत्रेण सुच्प्रत्ययः विहितः तत्र एकशब्दस्य सकृदादेशस्य विहितः
यथा सकृद्भुङ्क्ते इत्येवम्। एवं विभाषा बहोऽर्था अविप्रकृष्टस्य काले इति सूत्रेण धा प्रत्ययः विहितः। अत्र सर्वत्र गुणभूतां क्रियामादाय एव एते प्रत्ययाः प्रवर्तन्ते। एते साधुप्रयोगाश्च प्रसिद्धा एव लोके। अत्र च निर्वचने चेति सूत्रकारनिर्देश एव प्रमाणम्। द्विरिति लुडन्तयोगे लुट् प्रत्ययः गुणभूतक्रियामादाय एव प्रवृत्तः। तामेव पंक्तिं वच्मि इदानीं। द्विरिति सुच् प्रत्ययान्तयोगे ल्युट् प्रत्ययः नाम ल्युडन्तप्रयोगः वचनम् इति गुणभूतक्रियामादाय एव प्रवृत्तः। एवं द्विशयितव्यं द्विस्वकरः द्विर्हसितं द्विर्दत्तवान् द्विःकर्ता द्विःपाकः द्विर्भुक्त्वा गतः इत्यादीनां लोके अभिधानं प्रसिद्धतया वर्तते। अभिधानविषये द्वयी विवक्षा, प्रयोक्त्री लौकिकी च इति। प्रयोक्तृशब्देन व्यवहारार्थं प्रयोगकर्तारः ते च अपभ्रंशानपि प्रयुज्यन्ते। अतः तद्विवक्षा न शास्त्रप्रवृत्तो नियामिका भवति। एवं लोके यः शास्त्रार्थे अयं शब्दं धर्मबुद्ध्या परशिष्टबोधनाय शिष्टप्रयोक्तुम् इच्छति। शिष्टाश्च शब्दतत्त्वविदः साक्षात्कृतपरावराः आप्तशब्द अभिधेयाः तादृशपुरुषैः प्रयुक्तः शब्दः प्रामाणिकयति शास्त्रनिर्णयः। अत्र निर्वचने चेति सूत्रकारप्रयोग एव द्विप्रयोगो द्विर्वचनं महाभाष्यकारप्रयोग एव शिष्टशब्दाभिधेयः।